श्रीमहादेव उवाच ततो राम स्वयं प्राह हनुमन्तमुपस्थितं शृणुयत्वं प्रवक्ष्यामि ह्यात्मानात्मपरात्मना। आकाशस्य यथा भेदस्त्रिविधो दृश्यते महान्, जलाशये महाकाशस्तदवच्छिन्न एव हि प्रतिबिम्बाख्यमपरं दृश्यते त्रिविधं नभः। बुद्ध्यवच्छिन्न चैतन्यमेकं पूर्णमदापरम् आभासस्त्वपरं बिम्बभूतमेवं त्रिदाचितिः। साभासबुद्धे कर्तृत्वमविच्छिन्ने विकारिणि, साक्षिण्यारोप्यते भ्रान्ता जीवत्वं च तदा बुधैः। आभासस्तु मृषा बुद्धिरविद्याकार्यमुच्यते, अविच्छिन्नं तु तद्ब्रह्म विच्छेदस्तु विकल्पितः। अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपद्यते, त्वत्त्वमस्वादिवाक्यश्च साभासस्वाहमस्तदा। ऐक्यज्ञानं यदोत्पन्नं महावाक्येन चात्मनो, तदा विद्या स्वकार्यश्चर्या नश्यत्येव न संशयः। एतद्विज्ञाय मद्भक्तो मद्भावायोपपद्यते, मद्भक्तिविमुखानां हि शास्त्रगर्भेषु मुह्यतां। न ज्ञानं न च मोक्षः स्यात्तेषां जन्मशैतरपि, इदं रहस्यं हृदयं ममात्मात्मनो मयैव साक्षात्कथितं तवानकः। मद्भक्तिहीनाय षडाय न त्वया दातव्यमैन्द्रादपि राज्यदोऽधिकम्।